नमस्कारः। मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं चतुर्दशपाठस्य तृतीयं भागं पठामः। अन्तिमे अस्मिन् भागे पञ्चमी विभक्तिविषये वयं यत् पठितवन्तः तस्य अधुना परीक्षां कुर्मः। भवन्तः कोष्ठके लिखितानां शब्दानां सहायतया रिक्तस्थानानां पूर्तिं कुर्वन्तु। यत् वाक्यं निर्मितं भवति तस्य कृते एकः प्रश्नः अपि निर्मातव्यः। उदाहरणार्थं यथा मम भ्राता आगतवान्। अत्र कोष्ठके काशी इति अस्ति, अतः अहं रिक्तस्थाने काशीतः इति पदं पूरयामि। मम भ्राता काशीतः आगतवान् इति वाक्यं भवति। अधुना एतस्य वाक्यस्य कृते प्रश्ननिर्माणम् अपि करोमि। प्रश्नः भवति, मम भ्राता कुतः आगतवान्? कुतः अर्थात् कहाँ से। एवं प्रकारेण अन्येषाम् अपि निर्माणं कुर्वन्तु। प्रथमं वाक्यम् अस्ति, मम अग्रजः 10 प्रस्थितः। कोष्ठके गृहम् इति पदम् अस्ति, अतः रिक्तस्थाने गृहात् इति पदं पूरयामः। मम अग्रजः गृहात् 10 प्रस्थितः इति वाक्यं भवति। एतस्य वाक्यस्य कृते कः प्रश्नः भवितुमर्हति? मम अग्रजः कस्मात् 10 प्रस्थितः इति प्रश्नः भवति। द्वितीयम् अस्ति, अहं बहिः इतस्ततः अवकरं न क्षिपामि। वाक्ये बहिः इति शब्दः आगतः अस्ति। बहिः इति शब्दस्य योगे पञ्चमी विभक्तिः भवति इति वयं पूर्वं ज्ञातवन्तः। अतः कोष्ठके प्रदत्तस्य कक्षा इति शब्दस्य पञ्चमी विभक्तेः पदं रिक्तस्थाने पूरयामः। कक्षा इति शब्दस्य पञ्चमी विभक्तौ एकवचने किं रूपं भवति? कक्षायाः इति रूपं भवति। रिक्तस्थाने पूरयामः। अहं कक्षायाः बहिः इतस्ततः अवकरं न क्षिपामि इति वाक्यं भवति। अधुना एतस्य वाक्यस्य कृते प्रश्नम् अपि वदन्तु। अहं कस्याः बहिः इतस्ततः अवकरं न क्षिपामि इति प्रश्नः भवति। अग्रिमं वाक्यम् अस्ति, ऋते मम न कोऽपि सहायकः। ऋते इति शब्दस्य योगे का विभक्तिः भवति? पञ्चमी विभक्तिः भवति। ऋते इति शब्दस्य कः अर्थः भवति? ऋते इति शब्दस्य अर्थः भवति विना इति। तर्हि सम्पूर्णं वाक्यं लिखन्तु। ईश्वरात् ऋते मम न कोऽपि सहायकः। एतस्य वाक्यस्य कः प्रश्नः भवेत्? कस्मात् ऋते मम न कोऽपि सहायकः इति प्रश्नः भवति। चतुर्थम् अस्ति, अहं पूर्वं प्रार्थनां करोमि। कोष्ठके भोजनम् इति शब्दः अस्ति, अतः भोजनात् इति पञ्चमी विभक्तेः पदं रिक्तस्थाने पूरयामः। किमर्थं भोजनात् इति पदमेव प्रकोष्ठे पूरणीयम्? यतः वयं
पूर्वं पठितवन्तः यत् पूर्व इति शब्दस्य योगे अपि पञ्चमी विभक्तिः भवति। अतः एव भोजनात् इति पञ्चमी विभक्तेः पदं रिक्तस्थाने पूरयामः। वाक्यं भवति अहं भोजनात् पूर्वं प्रार्थनां करोमि इति। अत्र प्रश्नः एवं भवति, अहं कस्मात् पूर्वं प्रार्थनां करोमि इति। अग्रिमं भवति, लक्ष्मणः विना अयोध्यायां स्थातुं न इच्छति स्म। अत्र रिक्तस्थाने रामम् इति पदं पूरयामः। किमर्थं रामम् इति पदं पूरणीयम् अत्र? यतः वयम् एकादशे अभ्यासे पठितवन्तः यत् विना इति शब्दस्य योगे द्वितीया विभक्तिः भवति। यदि अहं रिक्तस्थाने रामात् इति पञ्चमी विभक्तेः पदं पूरयामि तर्हि अपि सम्यक् भवति, यतः एकादशे अभ्यासे अस्माभिः एतत् अपि पठितं यत् विना इति शब्दस्य योगे पञ्चमी विभक्तिः अपि भवति। अतः वाक्यं भवति, लक्ष्मणः रामात् अथवा रामं विना अयोध्यायां स्थातुं न इच्छति स्म। एतस्य वाक्यस्य कृते प्रश्नः भवति, लक्ष्मणः कस्मात् विना अयोध्यायां स्थातुं न इच्छति स्म इति। विना इति शब्दस्य योगे तृतीया विभक्तिः अपि भवति इत्यपि तत्रैव एकादशे अभ्यासे वयं पठितवन्तः। अतः लक्ष्मणः रामेण विना अयोध्यायां स्थातुं न इच्छति स्म इत्यपि वाक्यं भवितुम् अर्हति। अन्तिमं वाक्यम् अस्ति, अर्जुनः धनुर्विद्याम् अशिक्षत्। अत्र रिक्तस्थाने द्रोणात् इति पदं पूरयामः। किमर्थं द्रोणात् इति पदं पूरयामः? यतः अर्जुनः द्रोणस्य सकाशात् धनुर्विद्यायाः शिक्षां प्राप्तवान्। यस्मात् किमपि प्राप्यते तत्र पञ्चमी विभक्तिः भवति इति वयम् अस्मिन्नेव अभ्यासे आरम्भे पठितवन्तः। अतः द्रोणात् इति पदं रिक्तस्थाने पूरयामः। अर्जुनः द्रोणात् धनुर्विद्याम् अशिक्षत् इति वाक्यं भवति। एतस्य वाक्यस्य कृते प्रश्नः भवति, अर्जुनः कस्मात् धनुर्विद्याम् अशिक्षत् इति। मित्राणि, अस्मिन् अभ्यासे वयं यत् यत् पठितवन्तः तत् एकवारं स्मरामः। आरम्भे वयं पठितवन्तः यत् यस्मात् विश्लेषः भवति तत्र पञ्चमी विभक्तिः भवति। यथा वृक्षात् पत्रं पतति। अत्र वृक्षात् पत्रस्य विश्लेषः भवति। अतः वृक्षात् इति पञ्चमी विभक्तेः प्रयोगः क्रियते। यस्मात् विश्लेषः भवति तत् अपादानम् अपि कथ्यते। यथा अस्मिन् वाक्ये वृक्षात् विश्लेषः भवति, अतः वृक्षः अपादानम् अस्ति। अपादाने पञ्चमी विभक्तिः भवति इति नियमः अस्ति। ततः परं वयं पठितवन्तः यत् बहिः इति शब्दस्य योगे अपि पञ्चमी विभक्तिः भवति। यथा प्रकोष्ठात् बहिः शुनकः अस्ति। अस्मिन् वाक्ये बहिः इति शब्दः अस्ति, अतः प्रकोष्ठात् इति पञ्चमी विभक्तिः अस्ति। तदनन्तरम् अस्माभिः ज्ञातम्
यत् यस्मात् किमपि प्राप्यते तत्रापि पंचमी विभक्तेः प्रयोगः भवति। यथा मानवः धर्माचरणात् सुखं प्राप्नोति। अत्र धर्माचरणस्य सकाशात् सुखस्य प्राप्तिः भवति। अतः एव धर्माचरणात् इति पंचमी विभक्तेः प्रयोगः क्रियते। ततः अस्माभिः पठितं यत् यस्मात् अतिशयः भवति तत्रापि पंचमी विभक्तिः भवति। यथा देवदत्तात् यज्ञदत्तः बुद्धिमान् अस्ति। अत्र यज्ञदत्तः देवदत्तस्य अपेक्षया अतिशयेन बुद्धिमान् अस्ति। अतः एव देवदत्तात् इति पंचमी विभक्तेः प्रयोगः भवति। ततः परं यस्मात् बिभेति तत्रापि पंचमी विभक्तिः भवति इति वयं पठितवन्तः। यथा रावणः रामात् बिभेति। अत्र भयं रामस्य सकाशात् अस्ति। अतः एव रामात् इति पंचमी विभक्तेः प्रयोगः भवति। तदनन्तरम् अस्माभिः ज्ञातं यत् परपूर्वयोगे अपि पंचमी विभक्तिः भवति। यथा द्वितीयात् पूर्वः प्रथमः भवति, द्वितीयात् परः तृतीयः भवति इति। एतयोः वाक्ययोः मध्ये पूर्वः परः इति शब्दद्वयस्य योगः अस्ति। अतः एव द्वितीयात् इति पंचमी विभक्तेः प्रयोगः भवति। ततः अस्माभिः ज्ञातं यत् यस्माद् आरभ्यते तत्र अपि पंचमी विभक्तिः भवति। यथा हिमालयाद् आरभ्य समुद्रपर्यन्तम् आर्यावर्तः अस्ति। अत्र आरम्भः हिमालयस्य सकाशात् भवति। अतः हिमालयात् इति पंचमी विभक्तेः प्रयोगः भवति। मध्ये अस्माभिः एतत् अपि पठितं यत् पंचमी विभक्तेः अर्थे तः इत्यस्य प्रत्ययस्य प्रयोगः अपि क्रियते। यथा वृक्षतः पत्रं पतति, अर्थात् वृक्षात् पत्रं पतति इति अर्थः भवति। सर्वान्ते वयं पठितवन्तः यत् यस्मात् प्रमादः क्रियते तत्रापि पंचमी विभक्तिः भवति। यथा स्वाध्यायात् प्रमादं करोति, स्वाध्यायात् न प्रमदितव्यम् इत्यादि। एवं प्रकारेण अस्मिन् अभ्यासे वयं पंचमी विभक्तेः विषये पठितवन्तः। अग्रिमां विभक्तिम् अग्रिम अभ्यासस्य अनुशिक्षणे पठिष्यामः। धन्यवादः।